श्रीरामहृदयम्। ततो रामः स्वयं प्राह हनुमन्तमुपस्थितं, शृणु तत्त्वं प्रवक्ष्यामि ह्यत्मानात्मपरात्मनाम्। आकाशस्य यथा वेदा स्त्रीविधो दृश्यते महान्, जलाशये महाकाशस्तदवच्छिन्न एव हि, प्रतिबिम्बाख्यमपरं दृश्यते त्रिविधं नभः। बुद्ध्यावच्छिन्नचैतन्यमेकं पूर्णमतः परम्, आभासस्त्वपरं बिम्बभूतमेवं त्रिधा चितिः। साभासबुद्धेः कर्तृत्वमविच्छन्ने विकारिणि, साक्षिण्यारोप्यते भ्रान्त्या जीवत्वं च तथा बुद्धेः। आभासस्तु मृषा बुद्धिरविद्या कार्यमुच्यते, अविच्छिन्नं तु तद्ब्रह्म विच्छेदस्तु विकल्पतः। अविच्छिन्नस्य पूर्णेन एकत्वं प्रतिपाद्यते, तत्त्वमस्यादिवाक्यैश्च साभासस्याहमस्तथा। ऐक्यज्ञानं यतोत्पन्नं महावाक्येन चात्मनोः, तथा विद्या स्वकार्यैश्च नश्यत्येव न संशयः। एतद्विज्ञाय मद्भक्तो मद्भावयोपपद्यते, मद्भक्तिविमुखानां हि शास्त्रगर्त्येषु मुह्यतां। न ज्ञानं न च मोक्षः स्यात् येषां जन्मशतैरपि, इदं रहस्यं हृदयं ममात्मानो मयैव साक्षात् कथितं तव नघ। मद्भक्तिहीनाय शठाय न त्वया दातव्यमेन्द्रादपि अजत्तोऽधिकम्। इति श्रीरामहृदयं सम्पूर्णम्।